प्रियाः अन्तेवासिनः ई-स्नातकोत्तर संस्कृतपाठशालायां भवतां समेषां स्वागतम्। अहमस्मि भागीरथीनन्दः श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे अहं साहित्य विभागे आचार्यत्वेन कार्यं करोमि। अद्य वयं कालिदास विरचितं मेघदूतमिति खण्डकाव्यम् आधृत्य अध्ययनं करिष्यामः। कस्यापि ग्रन्थस्य पठनात् पूर्वं तस्य ग्रन्थस्य परिचयः तत्कर्तुश्च परिचयः ज्ञातव्यो भवति। अतः अद्य मेघदूतस्य अध्ययनात् पूर्वं वयं तत्प्रणेतुः महाकवेः कालिदासस्य परिचयं, तस्य समस्तकृतीनां तत्र च मेघदूतस्य परिचयम् अद्य अत्र पठिष्यामः। तस्य पठनेन ज्ञातभूमिकानां भवतां मूलमेघदूतपाठे उन्मुखीता प्रवर्तेत। अतः तद्विषयकान् प्रासंगिकान् बिन्दून् आधृत्य वयं सम्प्रति प्रकृतम् अनुसरामः। अति विपुलं किल संस्कृतवाङ्मयं। वेदाः, वेदाङ्गानि, पुराणानि, आयुर्वेदशास्त्रं, धनुर्वेदः, गान्धर्ववेदः, महाभारतं, रामायणं, कामशास्त्रम् इत्यादीनि अपराण्यपि शास्त्राणि अस्मिन्नेव संस्कृतवाङ्मये अन्तर्भवन्ति। अथ च अस्यैव संस्कृतवाङ्मयस्य विपुलतमत्वं प्रमाणयन्ति सुतरां समग्रेऽपि विश्वे। इदानीं समग्रे विश्वे न केवलं भारते यदपि संस्कृतसाहित्यं विरच्यमानं प्रवर्तते तदपि संस्कृतसाहित्यस्य विपुलतमत्वं प्रमाणयत् प्रवर्तते। कालिदासस्य सर्वाः अपि साहित्यकृतयः, भासस्य रूपकाणि, श्रीहर्षस्य महाकाव्यम्, अश्वघोषस्य महाकाव्यानि, स्तोत्रसाहित्यं, चम्पूसाहित्यं, गीतिकाव्यानि, खण्डकाव्यानि इत्यादीनि सर्वाण्यपि काव्यानि साहित्यस्य समग्रत्वं प्रतिपादयन्ति। संस्कृतसाहित्यं समग्रे विश्वे अत्यन्तम् उच्चतरे स्थाने संस्थापयन्ति। इदानीं महाकवेः कालिदासस्य मेघदूतं नाम खण्डकाव्यम् आदाय वयं पठामः। ततः पूर्वम् इदं तावत् प्रायेण समेषां विदुषाम् अवधेयं भवति यत् ग्रन्थस्य पठनात् पूर्वं तस्य पृष्ठभूमिः अवश्यं ज्ञातव्या भवति। किमर्थं तस्य काव्यस्य एतादृशं नाम, किञ्च तस्य प्रणेतुः कस्तावत् परिचयः इति एतावत् सर्वं ज्ञातव्यं भवति कस्यापि पाठकस्य। अतः तामेव परम्पराम् अनुसृत्य इदानीं पूर्वपीठिकारूपेण, भूमिकारूपेण वा वयं मेघदूतस्य परिचयं, तत्प्रणेतुः कालिदासस्य परिचयं च किञ्चित् अत्र पश्यामः। इदानीं किञ्चित् संस्कृतसाहित्यस्य महत्त्वविषये चर्चां कुर्मः। वेदाः एव प्रथमसाहित्यरूपेण परिगण्यन्ते। पुराणसाहित्यस्य सर्गप्रतिसर्गादि पञ्चलक्षणत्वं, दशलक्षणत्वं च विद्यमानमपि अनेकवर्णनेषु रमणीया साहित्यसुषमा विद्यते। लौकिकसाहित्यस्य प्रथमः अवतारः महर्षिणा वाल्मीकिना एव कृतः। एकस्मिन् दिने माध्यन्दिनशवनाय स्वाश्रमात् तमसा नदीं प्रति प्रस्थितः वाल्मीकिः व्याधेन व्यापादितं क्रौञ्चमिथुनादेकं भूमिपतितं ददर्श। तं विलोक्य संवेदनया शोकाभिभूतः वाल्मीकिः श्लोकरूपेण इदं जगाद। मा निषाद प्रतिष्ठां त्वमगमः शाश्वती समाः यत्क्रौञ्च मिथुनादेक मवधि काममोहितम्। इदमेव हि रामायणस्थं पद्यं प्रथमं लौकिकं पद्यं। रामायणमेव प्रथमं लौकिकं साहित्यं।
ततो व्यासस्य कृष्णद्वैपायनस्य महाभारतं, महाकविभासस्य रूपकाणि, कालिदासस्य काव्यानि, अश्वघोषस्य महाकाव्यानि एवं अपराणि च संस्कृतसाहित्यस्य समुच्चयं वर्धयन्ति। एवं भारवी, माघ, श्रीहर्ष, भट्टी, बाणभट्ट, दंडी, शूद्रक, भवभूति, अमरुक, जयदेव, मुरारी, विष्णुशर्म, राजशेखर, क्षेमेन्द्र, रत्नाकर प्रभृतयः बहवः कवयः संस्कृतसाहित्यस्य प्रचुरतां पोषयन्ति। एतादृशानां कवीनां काव्यपठनश्रवणदर्शनादिभिः सहृदयः सहसैव आह्लादितो भवति। येषां कविताकामिनी सहृदयानाम् अनिर्वचनीयकौतुकाय सुतरां प्रभवति। अतएव उक्तं जयदेव कविना, यस्याश्चोरश्चिकुरनिकरः कर्णपूरो मयूरो भासो हासः कविकुलगुरुः कालिदासो विलासः हर्षो हर्षो हृदयवसतिः पंचबाणस्तु बाणः केषां नैषा भवति कविता कामिनी कौतुकाय। अद्यापि संस्कृत साहित्यस्य रचना नानाविधाभिः निरवधि प्रचलति। साहित्यं च अनुक्रमेण पृथुतां भजते, परन्तु इदमेव सर्वस्वीकृतं यत् कालिदासो हि कविकुलगुरुः कविषु श्रेष्ठः एव। तत्र संस्कृतसाहित्ये कालिदासस्य कीदृशी स्थितिः, कीदृशं च महत्त्वम् इति सामान्यतः अत्र किञ्चित् भवतां पुरस्तात् प्रतिपाद्यते। कालिदासः न केवलं संस्कृतसाहित्ये अथवा न केवलं भारते प्रसिद्धः, अपितु विश्वसाहित्ये समग्रे विश्वे च सहृदयानां हृदयं कविश्रेष्ठरूपेण अधिरोहति। यद्यपि संस्कृतसाहित्ये भारवी, माघ, श्रीहर्ष, रत्नाकर, भवभूतिसदृशाः कवयः स्वस्वकाव्यवैशिष्ट्यद्वारेण प्रथन्ते, तथापि कालिदासः तेषु अग्रगण्यः वर्तत एव। कालिदासकवितायाः सकृदपि आस्वादनेन सहृदयः तस्य कवितासौन्दर्यं न विस्मरति। अतः कालिदासस्य श्रेष्ठता निर्विवादा एव। तदुक्तं कालिदासप्रशस्तौ यथार्थतः। पुरा कवीनां गणना प्रसंगे कनिष्ठिका धिष्ठित कालिदासा अद्यापि तत्तुल्य कवेरभावा दनामिका सार्थवती बभूव। कालिदास कवितायाः असाधारणत्वं तावत् उद्भटोक्तौ यथा कालिदास कविता नवम्बयो माहिषं दधि शशर्करं पयः एणमांसं ललनाशुकोमला संभवन्तु मम जन्म जन्मनि। इदानीम् एतादृशः महान् कविः तस्य क समयः स्यात् इति विषयम् अधिकृत्य किञ्चिदत्र भवतां पुरस्तादहं प्रस्तौमि। कालिदासस्य स्थितिसमयम् आदाय विदुषां परस्परम् ऐकमत्यं नास्ति। स्वयमेव कालिदासः स्वस्य निरभिमानितया कुत्रापि आत्मपरिचयं प्रत्यक्षतः परोक्षतः वा न लिखति। अतः समीक्षकाः स्वस्वानुमानेन कालिदासस्य समयं पुरस्कुर्वन्ति। ईशवीय पूर्वद्वितीयशतके कालिदासो बभूवेति प्रसिद्धः समीक्षकः डॉक्टर कुन्नन राजा अभिप्रयति। ईशातः षड्विंशतिवर्षेभ्यः पूर्वं विक्रमसंवत्संस्थापकः उज्जयिनी नरेशः विक्रमादित्यसंज्ञकः कालिदासस्य आश्रयदाता आसीदिति ईशवीय पूर्व प्रथमशतकमेव कालिदासस्य समयः इति केचन वदन्ति। रघुवंशस्थ कतिपयश्लोकानाम् आधारेण कालिदासः ईशवीय तृतीयशतके अभूदिति प्रसिद्धः ज्योतिषशास्त्रविचारकः केतकर महोदयः। आचार्यः के.बी. पाठक महोदयानुसारेण रघुवंशस्य कतिपयश्लोकानां प्रमाणेन
कालिदासः ईसवीय पञ्चमशतके स्थितः आसीत्। ईसवीय षष्ठशतकस्थं कालिदासं मन्यन्ते कृष्णमाचार्य, जेम्स् फर्ग्यूसन् प्रमुखाः विपश्चितः। द्वितीयचन्द्रगुप्तसमये चतुर्थशतके पञ्चमशतके वा कालिदासः बभूवेति कालिदाससमीक्षकः वासुदेवविष्णुमिरासि ब्रूते। एतादृशानि अनेकमतानि कालिदाससमयनिर्धारणे समीक्षकैः प्रदर्शितानि, परन्तु अद्यापि कालिदासस्य कालनिर्धारणं न स्पष्टतया प्रमाणितं विद्यते। यत्किमपि येन उच्यते तत् केवलं सामान्यतः अन्तःबाह्य प्रमाण प्रदर्शनपुरस्सरं किमपि अनुमाय उच्यते। वस्तुतः प्रकृतं सम्प्रति पुरस्तात् किमपि न विलसति। इदानीं कालिदासस्य व्यक्तिविषये किञ्चित् वयम् अत्र पश्यामः। प्रत्येकं मनुष्यस्य कापि विशिष्टा व्यक्तिः भवति। तथा भूता कापि विशिष्टा व्यक्तिः कालिदासस्य महाकवेः आसीत् इति तस्य काव्येभ्यः अस्माभिः ज्ञातुं शक्यते। तत्र दिङ्मात्रम् इदानीं तद्विषये चर्चा क्रियते। यद्यपि कालिदासस्य जन्मस्थानसमयादिपरिचयः प्रामाणिकतया सर्वेषाम् अगोचरः, तथापि तस्य व्यक्तिवैशिष्ट्यं नैव सन्दिग्धम्। कालिदासः कस्मिन् कुले उत्पन्नः, कौ तस्य पितरौ, का तस्य आजीविका, कस्तस्य गुरुः, कुतो लब्धा शिक्षा, किमु दाम्पत्यं तेन अङ्गीकृतं, का तस्य वंशपरम्परा इत्यादयः प्रश्नाः यद्यपि सम्प्रत्यपि अनुत्तरिताः सन्ति, तथापि कालिदासः श्रुतिस्मृतिसम्मतवैदिकधर्मानुयायी आसीदिति प्रतीयतेऽपि यत् स वर्णेन ब्राह्मणः, ऋषीणाम् आश्रमेषु गुरुकुले वा अधीतवान् आसीत्। तस्य सर्वेषु शास्त्रेषु सूक्ष्मा विचक्षणता आसीत्। सोऽपि निरभिमानः कविः आसीत्। शाकुन्तलादिनाटकेभ्यः तस्य विनोदप्रियता ज्ञातुं शक्यते। भूगोलस्य ज्ञानं तस्य सम्यक् आसीदिति मेघदूतम् एव प्रमाणम्। कुमारसम्भवेपि हिमालयस्य यथा वर्णनमस्ति तत् केवलं कल्पनाप्रसूतं न, अपितु वास्तविकमेव। कालिदासः शिवस्य उपासकः आसीत्, यतो हि तस्य काव्येषु भगवतः शिवस्य स्तुत्या मङ्गलाचरणं ग्रथितमस्ति। किं बहुना कुमारसम्भवमहाकाव्यस्य पार्वतीशिवौ एव नायिका नायकौ। अस्य च कवेः श्रेयसी प्रेयसी च समानः पक्षपातः आसीत्। इदानीं कालिदासकृतीनां विषये वयं किञ्चित् चर्चाम् उपस्थापयामः। सम्प्रति एवं भूताः अनेके ग्रन्थाः अस्माकं पुरतः दृश्यन्ते, येषां कालिदासकर्तृकत्वम् अस्माभिः अवलोक्यते, परन्तु समीक्षकैः सम्यक् परिशील्य इदं तावत् निश्चितं यत् कालिदासकृतित्वेन 7 एव ग्रन्थाः विद्यन्ते। तत्र कुमारसम्भवमिति महाकाव्यं, रघुवंशमिति महाकाव्यं, अभिज्ञानशाकुन्तलमिति नाटकं, विक्रमोर्वशीयमिति नाटकं, मालविकाग्निमित्रमिति नाटकं, खण्डकाव्यत्वेन च मेघदूतम् अथ च ऋतुसंहारम् इति 7 कृतयः कालिदासकृतित्वेन सिद्धाः वर्तन्ते। तत्र येषां कृतीनां कालिदासकर्तृत्वं प्रमाणयन्तः समीक्षकाः एवं वदन्ति यत् वर्णनशैल्या, शब्दप्रयोगदृष्ट्या, किञ्च अर्थस्य सुचारुप्रयोगात् अत्र कृतीनाम् अनेकशः साम्यदर्शनात् एताः एव 7 कृतयः कालिदासकर्तृकाः इति निश्चप्रचम् अभिप्रयन्ति समीक्षकाः। इदानीं येषां कृतीनां विषये एकैकशः किञ्चित् भवतां पुरस्तात् अहम् उपस्थापयामि। तत्र आदौ कुमारसम्भवमिति महाकाव्यम्। अस्मिन् महाकाव्ये 17 सर्गाः,
कुमारस्य कार्तिकेयस्य संभवः यस्मिन् तत् इति अस्य विग्रहः। अत्र शिवः नायकः, पार्वती च नायिका, अंगीरसः शृंगारः। पार्वतीशिवयोः प्रणयात् उत्पन्नः कुमारः कार्तिकेयः स्वर्गे उपद्रवकारिणं तारकासुरं हन्ति इति अयमेव संक्षिप्तः विषयः अस्य महाकाव्यस्य। रघुवंशं, रघोः वंशः वर्णितः यस्मिन् तदिति अस्य विग्रहः। इदमेकम् ऐतिहासिकं महाकाव्यम्। अस्मिन् विद्यन्ते 29 सर्गाः। अत्र इक्ष्वाकोः आरभ्य अग्निवर्णं यावत् समेऽपि रघुवंशीयाः राजानः क्रमेण वर्णिताः सन्ति। अस्मिन् महाकाव्ये दिलीपस्य पुत्रप्राप्तिः, रघोः दिग्विजयः, इन्दुमती स्वयंवरं, रामचरितं चेत्यादि विषयाः विशेषतो वर्णिताः सन्ति। तृतीयम् अभिज्ञानशाकुन्तलं नाम नाटकम्। अभिज्ञानेन गृहीता शकुन्तला यस्मिन् तदिति विग्रहः। इदमस्ति विश्वप्रसिद्धं नाटकम्। अस्मिन् 7 अंकाः। अत्र शकुन्तला दुष्यन्तयोः प्रणयगाथा नाटकीयशैल्या वर्णिता वर्तते। अत्र नायिका नायकयोः नाटकादौ मिलनं, ततो विरहः, अन्ते च पुनर्मिलनम् इति सुखान्तमिदं नाटकं। शृङ्गारोऽत्र अंगीरसः, कण्वः, अनसूया, प्रियंवदा, सारंगरवः, सारद्वतः, मारीचः इत्यादयः प्रमुखपात्राणि। चतुर्थं मालविकाग्निमित्रं नाम नाटकं। मालविका च अग्निमित्रश्च नायिकानायकौ यस्मिन् तत् इति विग्रहः। इदमेकं नाटकम्। अत्र विद्यन्ते 5 अंकाः। अत्र मालविकाग्निमित्रयोः नायिकानायकयोः प्रणयः चित्रितो वर्तते। गणदासस्य संगीतशालायां मालविकां विलोक्य अग्निमित्रस्य अनुरागः उत्पद्यते। अन्तिमाङ्के मालविका अग्निमित्रयोः विवाहः सम्पद्यते। धारिणी, गणदास, परिचारिकाः, विदूषकादयः अत्र अन्यपात्राणि भवन्ति। अंगीरसः अत्र शृङ्गारः। सुखान्तमिदं नाटकम्। पंचमं तावत् विक्रमोर्वशीयं नाटकम्। विक्रमश्च उर्वशी च नायकनायिके वर्णिते यस्मिन् तत् विक्रमोर्वशीयम् इदमपि एकं नाटकम्। अत्र सन्ति 5 अंकाः। उर्वशी पुरुरवसोः प्रणयगाथा अत्र वर्णिता। पुरुरवसा दैत्यात् उर्वश्याः रक्षणकारणात् तं प्रति तस्याः अनुरागः उत्पद्यते। परस्तात् द्वयोः एकः पुत्रः जायते। इन्द्रस्य आज्ञया उर्वशी एतस्य जन्मनः समाप्तिं यावत् पुरुरवसः निकटे निवसति इति नाटकमिदं सुखान्तं पर्यवस्यति। अंगीरसोऽत्र शृङ्गारः। राक्षस, विद्याधर कुमारी, परिचारिका इन्द्रादयः अत्र अन्यपात्राणि। प्रेयांसः छात्राः। इतः अस्माभिः दृष्टं यत् कालिदासेन यानि अत्र 3 नाटकानि विरचितानि तानि सुखान्तानि। इतः अवश्यम् अस्माभिः एकः सन्देशः प्राप्यते यत् भारतीयनाटकानि सुखान्तानि भवन्ति, यद्यपि पाश्चात्यनाटकानि दुःखान्तानि एव भवन्ति। सुखान्तनाटकत्वमेव भारतीयनाटकपरम्परायां विशेषः। भारतीयनाटकेषु इदं वर्णनं तावत् प्रथितमस्ति यत् आदौ मिलनं, ततो विरहः, तदनन्तरं विरहस्य चरमतायां प्राप्तायां सत्यां पुनः मिलनं। पुनः मिलने न केवलं तत्र विद्यमानानां पात्राणां सुखत्वं, प्रत्युत दर्शकानां, सामाजिकानाम् अथ च समग्र साहित्यादराणां सामाजिकानां तत्र सुखत्वम् अवश्यमेव प्रतिभाति। यद्यपि ततः परं मेघदूतस्य खण्डकाव्यस्य चर्चा करणीया भवति, परन्तु अत्र तस्यैव मेघदूतस्य मुख्यप्रासङ्गिकतया तदेव मेघदूतम् अन्ते वक्ष्यते। इदानीं ऋतुसंहारम् अत्र उपस्थाप्यते। सामान्यतः ऋतूनां संहारः नाम समुदायः वर्णितः यस्मिन् तत् इति विग्रहः। ऋतुसंहारम् एकं खण्डकाव्यम् अस्ति। अत्र ग्रीष्मकालात् आरभ्य वसन्तर्तोः यावत् षणां ऋतूनां रमणीयैः पद्यैः वर्णनं विद्यते।
वर्णनं च येषाम् अत्यन्तं प्राकृतिकमेव। इदानीं मेघदूतविषये किञ्चित् पश्यामः। मेघः एव दूतः यस्मिन् काव्ये अर्थात् खण्डकाव्ये तदेव मेघदूतमिति विग्रहः। मेघदूतमपि कालिदासकृतम् अपूर्वं खण्डकाव्यमेकमस्ति। इदमेव हि अस्मिन् पाठे पठनीयं वस्तु। मेघदूतं पूर्वमेघः उत्तरमेघश्चेति द्विधा विभक्तं। पूर्वमेघे 67 पद्यानि, उत्तरमेघे च 55 पद्यानि सन्ति। तत्र पूर्वमेघभागस्तु विषयवर्णनात्मकः, उत्तरमेघस्तु विरहवर्णनात्मकः रमणीयतरः। मेघदूते मेघप्रवाहद्वारेण राष्ट्रस्य समग्रा भौगोलिकी स्थितिः कालिदासेन प्रदर्शिता वर्तते, परन्तु कविः वस्तुविधानं रुचिपूर्णकाल्पनिकदृष्ट्या करोति। कश्चिद् यक्षः कुबेरस्य वर्षभोग्येन शापेन अलकापुरीस्थया प्रियया विरहितः रामगिरेः आश्रमेषु निवसति। तत्र वर्षर्तौ आषाढस्य प्रथमदिवसे नवीनं मेघम् आकाशे वीक्ष्य दूरस्थितायाः प्रियायाः निकटे कुशलसमाचारं प्रापयितुं तम् अनुरुणद्धि। तस्य मार्गे आगतानां स्थानानां रमणीयं वर्णनमपि तन्मुखेन दर्शयति कविः। इदानीं यत्किल मन्सून् इति उच्यते आङ्ग्लभाषया, तस्यैव प्रवाहः भारते केन प्रकारेण भवति इति आकेरलेभ्यः हिमालयं यावत् तस्य मार्गं दर्शयन् कालिदासः एतादृशं मेघदूताख्यं काव्यं व्यरचयदिति जनाः अवश्यमेव प्रमाणीकर्तुं शक्नुवन्ति। मेघदूते कस्तावत् वर्ण्यः विषयः इति जिज्ञासायामुच्यते। कुबेरशापेन प्रियाविरहितस्य रामगिरेः आश्रमेषु वसतः यक्षस्य अलकापुर्यां स्थितां स्वप्रियां प्रति मेघद्वारा कुशलवार्ताप्रेषणमेव मुख्यो वर्ण्यविषयः। अनेन विषयमाध्यमेन कालिदासः भारतीयप्रकृतिसुषमां मेघस्य मार्गमपि दर्शयितुं प्रयतते इति अयमपि विषयः व्यङ्ग्यरूपेण स्वीकर्तुं शक्यते। इदानीं कानि तावत् साहित्यिकतत्त्वानि मेघदूतस्य तद्विषये किञ्चित् प्रस्तौमि। मेघदूते मुख्यो रसः विप्रलम्भः शृङ्गारः, रीतिः वैदर्भिः, प्रसादश्च गुणः, उपमा कालिदासस्य इति प्रसिद्धा उक्तिः। अत्र बहुषु पद्येषु उपमालङ्कारः प्रयुक्तो विद्यते। तथापि अपरे रूपक, उत्प्रेक्षा, अर्थान्तरन्यास, व्यतिरेक, निदर्शन, दृष्टान्त, अतिशयोक्ति, दीपकादयः अर्थालङ्काराः प्रयुक्ताः वर्तन्ते। संस्कृतकाव्यजगति अनुपमं विद्यते मेघदूतम्। मित्राणि, इदं तावत् अस्माभिः अवधेयं यत् कालिदासः महाकविः, स च कश्चन प्रतिभावान् सामर्थ्यसम्पन्नः महाकविः। तस्य एकमेव प्रमाणम् अहमत्र भवतां पुरस्तात् प्रस्तोतुम् इच्छामि यत् कालिदासस्य कवितासु अलङ्काराः स्वतः एव परापतन्तः दृश्यन्ते। न कुत्रापि अनुप्रासप्रयोगे रुचिमान् न दृश्यते कालिदासः। किमर्थमित्युक्ते उक्तम् अस्माकम् आलङ्कारिकैः प्राचीनैः यत् पृथक् यत्ननिर्वर्त्यैः अलङ्कारैः काव्ये विद्यमानः आत्मा अथवा प्रमुखम् आस्वाद्यं वस्तु पराहतं भवति। अतः पृथक् यत्ननिर्वर्त्येषु अलङ्कारेषु न कदापि रुचिमान् भवति कश्चन सामर्थ्यवान् कविः। अतः कालिदासस्य कवितासु यदि कुत्रचित् कवितायां स्वतः एव अनुप्रास आयाति सा अन्या कथा, परन्तु न क्वापि कालिदासः स्वकवितायाम् अनुप्रासं, श्लेषं, यमकम्, अन्यं वा कमपि शब्दालङ्कारं प्रयोक्तुं तथा प्रयतमानः दृश्यते। इतः ज्ञायते यत् कालिदासः आत्मादरवान् कविः, प्रतिभासम्पन्नः, स्वाभाविकश्च। अतः ध्वनिकारेण ध्वन्यालोके एवमेव उक्तमस्ति, येनास्मिन् अतिविचित्रकविपरम्परावाहिनी संसारे
द्वित्राः पञ्चशाः वा महाकवयः कालिदासप्रभृतयः इति। पृष्ठेन ध्वनिकारेण आनन्दवर्धनेन प्रसृता इयं तावत् उक्तिः कालिदासस्य कीदृशं महाकवित्वम् इति प्रतिपादयति। किञ्च अलङ्काराणां विषये स एव ध्वनिकारः वदति यत् रससमाहितचेतसः प्रतिभानवतः सुकवेः अलङ्काराः अहम् अहं पूर्विकया परापतन्ति। अर्थात् यदा कविः रसप्रवाहे अवधानवान् स्वाभाविकगतिकः काव्ये सम्पद्यते तत्र अलङ्काराः स्वतः एव आपतन्ति। तादृशाः अनेके प्रयोगाः मेघदूतेऽपि अस्माभिः द्रष्टुं शक्यन्ते। उक्तमस्ति माघे मेघे गतं वयः। अस्य अयं तावत् अभिप्रायः यत् मेघदूतस्य पठनेन पुनः पुनः तासु तासु एव कवितासु नवः नवः अर्थः प्रतीयते, नवं नवं च अर्थम् आस्वादयति सामाजिकः। एतस्मादेव कारणात् एकेन वाक्येन इदं तावत् अत्र भवतां पुरस्तात् कथयितुं शक्यते यत् कालिदासः तथाभूतः सामर्थ्यवान् प्रतिभावांश्च कविः यस्य कवितापठनेन पुनः पुनः नवं नवम् अर्थम् आस्वादयति सामाजिकः सहृदयः पाठकः। अतः मेघदूतम् अस्मादेव कारणात् विशिष्टं यत् प्रतिपदमत्र यत् सौन्दर्यं या रुचिरता अत्र विद्यते सा एव न गूढा न च अगूढा। प्रत्युत नवनवसौन्दर्यशालिनी कविता अत्र कालिदासस्य लेखनीतः प्रसृता दृश्यते। अस्मादेव कारणात् कालिदासः महाकविः। इदानीं प्रकृते मेघदूते प्रकृतिवर्णनम् अहमत्र भवतां पुरस्तात् उपस्थापयामि। कालिदासस्य काव्येषु प्रकृतिवर्णनम् इतरकविकाव्यापेक्षया निरुपमं विद्यते। अस्य काव्येषु गिरि, सागर, नदी, सरोवर, वन, सूर्य, चंद्र, रात्रि, दिवस, वनस्पति, लता, पशु, पक्षि प्रभृतीनां प्रकृतिगतानां वस्तूनां हृदयावर्जकं चित्रं वर्णितं विद्यते। कालिदासवर्णितायाः प्रकृतेः इदं वैशिष्ट्यं यत् क्वापि प्रकृतिगतं वस्तु देवत्वं मानवीयभावं च अनुसन्दधाति। मेघदूतेऽपि कालिदासः प्रकृतिमानवयोः व्यवहारसाम्यं प्रदर्शयन् प्रकृतिं सजीवां प्रतिपादयति। तत्र यक्षः मेघम् उपदिशति त्वम् अवश्यं प्रियसखं रामगिरिम् आलिङ्ग्य आपृच्छस्व। यः रामगिरिः तव विरहजन्यम् उष्णं बाष्पं चिराय मुञ्चति इति। तदिदं पद्यम् आपृच्छस्व प्रियसखममुं तुङ्गमालिङ्ग्यशैलं वन्द्यैः पुंसामधिपतिपदैः रङ्कितं मेखलासु। काले काले भवति भवतो यस्य संयोगमेत्य स्नेह व्यक्तिश्चिरविरहजं मुञ्चतो बाष्पमुष्णम्। एवमपि निर्जीवम् आम्रकूटपर्वतं पृथ्वीनायिकायाः स्तनमण्डलमिव वर्णयन् कालिदासः प्रकृतेः मानवीकरणे यत्नवान् कविः स्पष्टं प्रतीयते। तत्पद्यं यथा छन्नोपान्तः परिणतफलद्योतिभिः काननाम्रैः त्वय्यारूढे शिखरमचलः स्निग्धवेणी सवन्ने नूनं यास्यत्यमरमिथुन
प्रेक्षणीयामवस्थां मध्ये श्यामः स्तन इव भुवः शेषविस्तार पाण्डुः। एवं भूतानि अनेकानि उदाहरणानि मेघदूते वर्तन्ते, जिज्ञासवः स्वयं तानि उन्नेतुं शक्नुवन्ति। इदानीं मेघदूतस्य साहित्यजगति कः उत्कर्षः इति किञ्चित् चर्च्यते। माघे मेघे गतं वयः इति मल्लिनाथस्य उक्तिः मेघदूतस्य प्रशस्तिं प्रस्तौति। मेघदूतस्य काव्यसौष्ठवम् अनुपमम्। कुबेरशापेन पत्नीवियुक्तस्य यक्षस्य मेघद्वारा सन्देशप्रेषणं विषयीकृत्य रचितमिदं खण्डकाव्यं विप्रलम्भशृङ्गारस्य निरुपमसुषमां पुरस्करोति। सोऽयं विप्रलम्भशृङ्गारोऽत्र परमं परिपोषं प्राप्तः इति दृश्यते। उत्तरमेघे अस्य प्रकृष्टानि उदाहरणानि बहुनि प्राप्यन्ते। पत्नीविरहेण अतिभावविह्वलतया अक्षिभ्यां सद्यः अश्रुपातं यक्षस्य वर्णयन् एवं लिखति कविः। त्वामालेख्य प्रणयकुपितां धातुरागैः शिलायामात्मानं ते चरणपतितं यावदिच्छामि कर्तुम् अस्रैस्तावन् मुहुरुपचितैः दृष्टिरालूप्यते मे क्रूरः तस्मिन्नपि न सहते संगमं नौ कृतान्तः। कवित्वस्य नितान्त मौलिकतायाः पराकाष्ठा मेघदूते राजते। अत्र कालिदासेन ग्रथिताः सूक्तयः अपि अनन्याः। तथा हि आशाबन्धः कुसुमसदृशं प्रायशो ह्यङ्गनानां सद्यः पाति प्रणयहृदयं विप्रयोगे रुणद्धि। कामार्ता हि प्रकृतिकृपणाश्चेतनाश्चेतनेषु के वा न स्युः परिभवपदं निष्फलारम्भजत्नाः। याच्या मोघा वरमधिगुणे नाधमे लब्धकामा रिक्तः सर्वो भवति हि लघु पूर्णता गौरवाय। स्त्रीणामाद्यं प्रणयवचनं विभ्रमो हि प्रियेषु कस्यात्यन्तं सुखमुपनतं दुःखमेकान्ततो वा नीचैर्गच्छत्युपरि च दशा चक्रनेमि क्रमेण। एवं अन्याः अपि शिक्षाप्रदाः सूक्तयः मेघदूते वर्तन्ते। मन्दाक्रान्ताच्छन्दसा रचितत्वात् मेघदूतस्य गेयतापि सद्यः सहृदयमनोग्राह्या भवति। मन्दाक्रान्ताच्छन्दसः कः अर्थः इति। मन्दम् आक्रान्ता अर्थात् शनैः शनैः आक्रान्ततां या गच्छति सा एव मन्दाक्रान्तः। नगराणां नदीनां स्थलानां पर्वतानां च वर्णनं नूनमेव अनतिसाधारणतां धत्ते। मेघदूतं निर्व्याजस्य निश्चलस्य च प्रेम्णः उपदेशं ददाति। परस्परम् अतिशयविरहेऽपि यक्षमिथुनस्य संयमभङ्गो न भवति। मेघदूते शृङ्गाररससमावेशेऽपि मध्ये मध्ये देवनदीनां शिवस्कन्दकृष्णबलरामादिदेवानाम् आनुषङ्गिकवर्णना कारणात् आध्यात्मिकतायाः स्पर्शोऽपि अनुभवितुं शक्यते। गुणालङ्काररीतीनां च समुचितः प्रयोगः मेघदूते दृश्यते। तेन तस्य उत्कर्षः प्रगुणी भवति। मानवसंवेदनायाः प्रकृष्टप्रमाणभूतोऽयं ग्रन्थः इति नास्ति संशयः। प्रियाः छात्राः, अन्त्ये विषयाणां संग्रहप्रसङ्गे इदं तावत् अहं भवतां पुरस्तात् वक्तुम् इच्छामि यत् अस्मिन्नेव पाठे अस्माभिः मेघदूतस्य कर्तुः महाकवेः कालिदासस्य समयः, कृतयः, व्यक्तिः, परिचयः इत्यादयः विषयाः चर्चिताः। तत्र कृतीनां तासु कृतिषु च विशेषतः मेघदूतस्य वैशिष्ट्यं, तस्य उत्कर्षः, तस्य वर्ण्यविषयः, तत्र रचनाशैली इति एतादृशाः विषयाः अपि संक्षेपेण अस्माभिः अत्र चर्चिताः। यद्यपि
कालिदासस्य मेघदूतस्य च परिचयविषये अपराणि अपि बहूनि कथ्यानि भवन्ति, बहूनि तत्त्वानि भवन्ति, तथापि समयानुरोधेन अत्र मया एतावन्मात्रं भवतां पुरस्तात् उपस्थापितम्। कालिदासविषये मेघदूतविषये च अधिकं किमपि विज्ञातुं भवन्तः तानि पुस्तकानि पुस्तकालयेभ्यः संगृह्य ततः विषयान् ग्रहीतुम् अहम् उत्प्रेरयामि। इतः परं मेघदूतस्य विषयं सम्यक् विज्ञातुम् अयं तावत् विषयः भवद्भिः आदौ मनसि स्थिरीकरणीयः इति एतावन्मात्रम् अत्र अस्मिन् पाठे भवतां पुरतः उपस्थाय अहं विरमामि विस्तरात्। धन्यवादः। नमो नमः।